पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। सर्वेभ्यः नमो नमः। आदौ क्षम्यतां क्षमां याचे। अद्य केनापि आवश्यककार्येण विलम्बः जातः, अतः क्षमां याचे। अद्य संस्कृतसम्भाषणस्य पञ्चमः दिवसः। प्रथमे दिवसे मम नाम, भवतः नाम, भवत्याः नाम, भवान् कुतः, भवती कुतः, अहं महाराष्ट्रतः अस्मि एतावत् दृष्टम् अस्माभिः। द्वितीये दिवसे रामः, रामाः, पठति, पठन्ति पुल्लिङ्गशब्दस्य विषये अस्माभिः दृष्टम्। तृतीये दिवसे स्त्रीलिङ्गशब्दानां ज्ञानम् अस्माभिः प्राप्तम्। सीता, एका सीता, सीताः अनेकाः, अनेकाः सीताः, सीताः, सीता पठति, सीताः पठति। यदा क्रियापदस्य प्रयोगं कुर्मः तदा लिङ्गभेदः नास्ति, लिङ्गभेदः नास्ति। यदा क्रियापदस्य वा क्रियापदानां प्रयोगं कुर्मः तदा लिङ्गभेदः नास्ति। जेव्हा आपण क्रियापदांचा वापर करतो त्यावेळी त्या ठिकाणी काय लिंगभेद नसतो। रामः पठति, सीता पठति, पत्रं पतति, सर्वं समानमेव। यदा क्रियापदस्य विषये लेखितुम् इच्छामः तदा अस्तु। क्रियापदः कदा भिन्नं भवति? यदा कर्ता भिन्नम् अस्ति तदा क्रियापदः अपि भिन्नः भवति। शृण्वन्तु, यदा कर्ता भिन्नः अस्ति तदा क्रियापदः अपि भिन्नं भवति। रामः पठति, अहं पठामि। अहं भिन्नः कर्ता, अतः पठति स्थाने पठामि भवति। सरलम्। अहं पठामि, वयं पठामः। अहं पठामि, वयं पठामः। इदानीं किं करणीयम्? इदानीं रामः पठति, रामाः पठन्ति। अहं पठामि, वयं पठामः इति सम्यक् ज्ञातव्यम् अस्माभिः। एतानि चत्वारि वाक्यानि सम्यक् ज्ञातव्यानि। चत्वारि वाक्यानि अस्माभिः सम्यक् ज्ञातव्यानि। गच्छति, आगच्छति, लिखति, पठति, हसति, क्रन्दति, खादति, त्यजति। वदन्तु क्रियापदाः, क्रियापदाः वदन्तु। क्रीडति, पिबति, पिबति, पिबति न दृष्टं। ह्यः किं किं दृष्टं तदेव वदतु। धावति, चलति, गच्छति, आगच्छति। यः एका बालिका, षट् चित्राणि आसन्। अस्तु। इतोपि अस्ति, नास्ति, अस्ति, नास्ति अस्माभिः दृष्टम्। मुखम् अस्ति, दन्ताः न सन्ति, दन्तः नास्ति, एतद् दृष्टम्। अत्र
तत्र कुत्र अन्यत्र सर्वत्र एकत्र अस्माभिः दृष्टम्। शीघ्रम् एकं गीतं गायामः, अनन्तरं पश्यामः। कः गातुमिच्छति मम पश्चात्? कः गातुमिच्छति? का गातुमिच्छति? वदन्तु, शीघ्रं वदन्तु, समयः नास्ति, क्षम्यताम्। कः अस्ति? अहं गायामि। अस्तु। हा। गतभीतयो गतभीतयो धृतनीतयो द्रुतनीतयो दृढशक्तयो निखिला दृढशक्तयो निखिला यामो वयम् यामो वयं समराङ्गणम् समराङ्गणम् विजयार्थिनो बालाः विजयार्थिनो बालाः। सम्यक्। एकमेकं चरणं पङ्क्तिं गायामि। गतभीतयो धृतनीतयो दृढशक्तयो निखिला। गतभीतयो धृतनीतयो दृढशक्तयो निखिला यामो वयं समराङ्गणम् विजयार्थिनो बाला। यामो वयं समराङ्गणं विजयार्थिनो बाला। ऐका आता पुनर्मन्तो शृण्वन्तु। पूर्णं गायामि, चरणद्वयं पङ्क्तिद्वयं गायामि। गतभीतयो धृतनीतयो गतभीतयो धृतनीतयो दृढशक्तयो निखिला यामो वयं समराङ्गणम् विजयार्थिनो बालाः शूरा वयं धीरा वयं वीरा वयं सुतरां गुणशालिनो बलशालिनो जय नयगामिनो नितराम्। अद्यतनः अभ्यासः कुर्मः। अस्तु। पश्यतु, अस्माभिः रामाः दृष्टं पठितम् अवगतम्। इदानीं सर्वनामस्य विषये ज्ञास्यामः। इदानीं सर्वनामस्य विषये अवगमिष्यामः। पश्यतु, गुरुदेवः, एषः अस्माकं गुरुदेवः चिन्मयानन्दः। गुरुदेवः दूरे अस्ति वा समीपम् अस्ति? दूरे अस्ति। दूरे अस्ति।
बघा, संस्कृत शिकत असताना सगळ्यांनी एक गोष्ट लक्षात घ्यायची, जेव्हा आपण प्रश्न विचारू त्यावेळी फक्त उत्तर द्यायचं नाहीये. यदा कदापि अहम प्रश्नं पृच्छामि तदा केवलम उत्तरम न दास्यामः, केवलम उत्तरम न यच्छन्तु, पूर्णं वाक्यं वदन्तु. एषः कः अस्ति? एषः गुरुदेवः अस्ति. एतत् सम्यक् वाक्यम्. यदा अहं पृच्छामि एषः कः अस्ति? गुरुदेवः अस्ति इति असम्यक् वाक्यम्. उत्तरं सम्यक् एव अस्ति, साधु एव अस्ति, किन्तु अस्माभिः पूर्णवाक्यम् एव वदनीयम्. कळलं का? हो. आम. पूर्ण वाक्यातच बोलायचं. जरी मी उत्तर छोटच असेल पण आपल्याला बोलायचे पूर्ण वाक्य. एतत् चित्रं कस्य अस्ति? एतत् चित्रं गुरुदेवस्य अस्ति. उत एषः चित्रः गुरुदेवस्य, एषः चित्रः गुरुदेवस्य. अहं कथं दर्शयामि गुरुदेवं? सः गुरुदेवः, सः गुरुदेवः. यदा गुरुदेवः दूरे अस्ति, दूरे तिष्ठति, तदा कस्य सर्वनामस्य प्रयोगं करोमि? सः. जेव्हा एखादी दूरची पुल्लिंग वस्तू दाखवायची असेल त्यावेळी मी काय म्हणणार? सः गुरुदेवः. अवगतं किल? अवगतम्. अवगतं. सः गुरुदेवः. इदानीं सः कः? प्रश्नं कथं प्रष्टव्यं जानन्तु, जानन्तु. प्रश्नः कथं प्रष्टव्यः इति सर्वे जानन्तु. प्रश्न कसा विचारायचा? सः गुरुदेवः. सः कः? बोला. सः शिवाजी महाराज. सः छत्रपति शिवाजी महाराजः. प्रश्नः कथं प्रष्टव्यः? सः कः? सः गुरुदेवः उत सः शिवराजः. शिवाजी महाराजस्य स्थाने शिवराजः प्रयोगः सरलः अस्ति. शिवाजी का विभक्ति, महाराजः कः शब्द, सर्वं त्यक्त्वा शिवराजः सरलं शब्दं योजयन्तु. अस्तु. सः शिवराजः. सः कः? बोला. आद्य शंकराचार्यः. सः आदिगुरु शंकराचार्यः. पश्यन्तु, सर्वे शृण्वन्तु. अस्माकं भारतस्य युवकाः, अस्माकं राष्ट्रस्य लघु लघु बालकाः एतेषां महतां विभूतीनां नामानि न जानन्ति. अवगच्छन्ति अहं किं वदामि? आपल्या भारतातील मुलांना, तरुणांना हे कोण आहेत माहिती नाहीत. एतत् अस्माकं दुर्दैवम्. एतत् अस्माकं कार्यम् अस्ति यत् सर्वे युवकाः, सर्वे शिशवः, सर्वे बालकाः, सर्वे बालिकाः एतान् सर्वान् विभूतीन् जानन्ति. एतत् अस्माकं कार्यम्. सः कः अस्ति? सः शंकराचार्यः. कळालं? आम. सर्वे सर सर्वे सर्वे मया सह चलन्ति किल? सः आदिदेव शंकराचार्यः गुरुमास्ति ऐसा न बता. गुरुः अस्ति. पश्यतु,
इदानीं वयं पञ्चमे दिवसे स्मः, अतः गुरुः, कविः तादृशान् शब्दान् वयं न प्रयोगं कुर्मः। अद्य पञ्चमः दिवसः। यदा अग्रे अग्रे गच्छामः तदा दुष्करं दुष्करं कठिनं कठिनं शब्दानां प्रयोगं कुर्मः। इदानीं सरलं सरलं शब्दम् अस्माभिः प्रयुज्यते। सः शङ्कराचार्यः। सः कः? सः स्वामी विवेकानन्दः। सः स्वामी विवेकानन्दः। स्वामी विवेकानन्दस्य पूर्वनाम किम् अस्ति? कोऽपि जानाति? नरेन्द्र। नरेन्द्रः। पूर्वनाम सन्न्यासात् पूर्व नाम नरेन्द्रः इति अस्ति। सः विवेकानन्दः। सः अस्माकम् इष्टदेवता, विघ्नहर्ता, कर्ता, धर्ता, भर्ता सर्वं। सः कः? सः गजाननः। सः गजाननः। सः गणेशः। सः विनायकः। विनायकः। कति नामानि वदामि? बहवः अनन्ताः नामानि सन्ति। सः गणेशः। गण इत्युक्ते ग्रुप्, समूहः। तेषां समूहानाम् ईशः गणेशः। गण इत्युक्ते समूहः, तेषाम् ईशः, तेषां नियामकः, तेषां स्वामी ईशः गणेशः। अस्तु, सः यदा वस्तु, व्यक्तिः दूरे अस्ति तदा कस्य शब्दस्य प्रयोगं करोमि? सः। सः। कदा करोमि? यदा पुल्लिङ्गः शब्दः अस्ति तदा एव। अग्रे पश्यामः। इदानीं रामः दूरे अस्ति वा समीपे अस्ति? समीपे अस्ति। समीपे अस्ति। यदा रामः समीपं वर्तते, समीपम् अस्ति, तदा एषः श्रीरामः इति वदामि। एषः श्रीरामः। शृण्वन्तु, श्रवणम् अत्यन्तं महत्त्वपूर्णं भवति यदा सम्भाषणं कर्तुम् इच्छामः तदा। सः यदि दूरे अस्ति, एषः यदि समीपे, समीपं भवति तदा। एषः श्रीरामः। सर्वे वदन्तु, एषः कः? एषः श्रीरामः। एषः श्रीरामः। इदानीम् अस्माकं भारतस्य शूरः, वीरः, धीरः एषः कः? न जानन्ति किल? पृथ्वीराज। महाराणा प्रताप। एषः प्रतापः। एकेरी वाक्यात नाव घेऊ नये, किन्तु अत्र पठनार्थं वयं स्वीकुर्मः। एषः प्रतापः, महाराणा प्रतापः अस्ति। अस्ति अत्र निहितमस्ति, चिन्ता नास्ति। सः यदि दूरे, एषः यदि समीपे। एषः कः? भगतसिंहः। एषः भगत सिंहः। भगत सिंह, संस्कृते भगत सिंहः। एषः भगत सिंहः। सः एषः मध्ये कः भेदः? संस्कृते वक्तुं प्रयत्नं करोतु। सः एषः
मध्ये कः भेदः? चुकू द्या. यदि यदि समीप अस्ति हा. सः यदि दूरे यदि दूरे अस्ति सः यदि समीप अस्ति एषः उत्तमं. यदि व्यक्तिः वस्तु स्थानं दूरे अस्ति तदा सः सर्वनाम्नः प्रयोगं करोमि. यदि व्यक्तिः वस्तु स्थानं समीपे अस्ति तदा एषः नाम्नः प्रयोगं करोमि. आहा. एषः एपीजे अब्दुल कलाम अस्माकं हो विज्ञानविषये विज्ञानस्य ईश्वरः, विज्ञानस्य प्रभुः, भारतस्य विज्ञानस्य प्रभुः, निस्वार्थी व्यक्तिमत्वम्. एषः अब्दुल कलामः एषः कलामः. उत्तमम्. अग्रे गच्छामः. एषः अस्माकम् आनन्दः. श्रीकृष्णः. एषः न केवलं श्रीकृष्णः, एषः अस्माकम् आनन्दः. एषः कः? एषः गोविन्दः एषः गोविन्दः. इतोपि नाम वदतु. वदन्तु. एषः बालकृष्ण. बालकृष्णः. एषः बालकृष्णः. इतोपि म्हणजे अजून इतोपि एकं नाम वदतु. आमां वदन्तु. एषः माखन चोरः. एषः नवनीतचोरः. नवनीतचोरः. आम्. वदन्तु. मुकुन्दः. एषः चित्तचोरः एषः श्रीकृष्ण चित्तचोरः गोविंद हरि एकमेकम्. मुरारी. हा. एषः वासुदेवः. एषः वासुदेवः. वसुदेवस्य पुत्रः इति वासुदेवः. वासुदेवः. वदन्तु नामानि. यशोदानन्दनः. गोविंद. एषः यशोदानन्दनः. वाव. देवकीनन्दनः. केशवः. देवकीनन्दनः. माधवः. कृष्णः. कर्षति इति कृष्णः. यः अस्मान् सर्वान् तस्य समीपे कर्षति, अतः कृष्णः. नन्दनन्दनः. नन्दनन्दनः. एषः गोपालकः. एषः गोपालः, गोपालकः. गोनाम् इन्द्रियाणि पालयति इति गोपालः. एषः हा. एषः ऋषिकेशः. ऋषिकेश इत्युक्ते जानामि, इदानीं न स्मरामि. विठ्ठल महाराज. ऋषिकेश म्हणजे काय? इंद्रियांचा स्वामी. यस, सम्यक्. एषः सः दूरे, एषः समीपे. सर्वे अवगतवन्तः किल? अवगतवन्तः. हे बघा, संस्कृत एवढं सोपं आहे समोर बोलण्यासाठी. जर बोलणाराच बोलत असेल तर त्याचंच आपल्याला कॉपी करायचंय. सर्वे अवगतवन्तः किंवा सर्वे अवगतवन्तः. सः एषः. इदानीम् अग्रे गच्छामः किल? आम्. आम् हो न नाही. पुनः एकवारं पश्यतु. इदानीं व्यक्ति वस्तु स्थानं दूरे अस्ति वा समीपे अस्ति? दूरे अस्ति. दूरे अस्ति. इदानीं पुल्लिङ्गः शब्दः अस्ति वा स्त्रीलिङ्गः शब्दः अस्ति? पुल्लिङ्ग शब्दः अस्ति. कथं? पुल्लिङ्गम् अस्माभिः पूर्वमेव दृष्टम्. स्त्रीलिङ्ग. सा उमा. सा उमा. सी म्हणतो मी पण. पश्यन्तु. सः कृष्णः, सा उमा. उमा कस्य भार्या अस्ति? प्रश्न व्यवस्थित आहे का? उमा कस्य भार्या अस्ति? उमा महादेव भगवान शंकरस्य भाषा अस्ति.
उमा प्रश्न व्यवस्थित ऐकला तर उत्तर बरोबर येईल. उमा कस्य भार्या अस्ति? उमा भगवान शंकरस्य भार्या अस्ति. हा, ज्यांना आधीच माहिती आहे त्यांनी थोडस हळूहळू घ्या. ज्यांना बिलकुल माहित नाही असे बरेच जण आहेत. हा, उमा प्रयत्न करा, चुकू द्या. त्रुटीही भवेत्, त्रुटयः भवेयुः, चिंता नास्ति, चिंता मा कुर्वन्तु. सा उमा. उमा गणेशः अधः उपविशति, कार्तिकेयः अंके उपविशति. गणेशः अस्मिन् चित्रे खिन्नः वर्तते वा? न, सः चिन्तयन् अस्ति. अस्तु अस्तु. सा उमा. अग्रे गच्छामः. सा का, प्रश्न व्यवस्थित आहे का? सा का, सा काली माता. दुर्गा माता. दुर्गा. दुर्गा. सा दुर्गा. बघा प्रश्न व्यवस्थित आहे का? सह कह, सा का, पश्यतु. सा दुर्गा. दुर्गा. काली माता कृष्णवर्ण अस्ति खलु? या आम आम. आम आम आम. आम्. सा का, सा सा सरस्वती माता. माता. सा सरस्वती माता. अस्माकं विद्यानां जननी, विद्यानां दात्री सरस्वती माता. सरस्वत्याः कृपा सर्वेषु भवन्तु इति प्रार्थयामि. सरस्वत्याः कृपा, सरस्वती मातुः कृपा सर्वेषु छात्रेषु छात्रासु भवन्तु इति मनसा प्रार्थयामि, हृदयेन प्रार्थयामि. सा सरस्वती. सा का, बोला. सा सरस्वती माता. सरस्वती माता. जरी तुम्हाला माहिती असलं तरी मी तुमच्या मुखामध्ये शब्द येण्यासाठी बोलतो. बाप रे. सा का, सा राणी लक्ष्मीबाई. या सा का, प्रश्न व्यवस्थित आहे का? नुसतं उत्तराकडे फोकस नको, प्रश्न पण सा आहे. सा राणी लक्ष्मीबाई. सा लक्ष्मीबाई. सा राज्ञी लक्ष्मीबाई. राज्ञः राजा पुल्लिंग, राज्ञी स्त्रीलिंग. सा राज्ञी लक्ष्मीबाई. अग्रे गच्छामः. आहा. सा का, कल्पना. कल्पना. कल्पना चावला. सा कल्पना. सा कल्पना. अस्तु, अहं न स्मरामि. सा का, सा कोऽपि जानाति? मॅडम कोऽपि क्युरी. जानाति? कापि जानाति? भगिनी निवेदिता. का भगिनी? निवेदिता. यस. सा निवेदिता. सा निवेदिता. अस्तु. वाह. सा का, सा सुषमा. उमा भारती. नाही. न. दिल्लीच्या पंत देहली राज्यस्य मुख्यमंत्री सुशील. सा सुषमा स्वराज. सुषमा स्वराज. सा उत्तमा वक्ता आसीत्. सा उत्तमा वक्ता. तस्याः संसद्मध्ये यानि भाषणानि अभवन् तानि सर्वाणि भाषणानि शृण्वन्तु. देशभक्तिः का अस्ति, कथं देशं
सेवितव्यं सर्वं सा राष्ट्रेषु प्रदर्शितवती। देशभक्ति क्या अस्ति? देशभक्ति का अस्ति? उत्तमा महिला सा सुष्मा। अस्तु। आम्। सुधा सुधा मूर्ती सा सुधा। एतदेव एतेन एव शब्देन वयं निर्देश्यामः। सा सुधा मूर्ति स्त्रीलिंग अस्ति, अतः मूर्ति। सा सुधा मूर्ति पुल्लिंग अस्ति चेत् मूर्तिः। सा यदा व्यक्तिः वस्तु स्थानं दूरे भवति तदा सा। यदा समीपे अस्ति तदा कथम्? एषा। कथं वक्तव्यम्? एषा पुल्लिङ्गः, एषः स्त्रीलिङ्गः, एषा। एषा का? एषा अस्माकं स्वाभिमानी। लता मंगेशकर। यथा एषा लता दीदी। यथा एषा लता। आम्। एषा का? एषा का? न सरस्वती। एषा मीरा। न अत्र कोऽपि रामकृष्ण परमहंसांची शारदा देवी। आम्। एषा रामकृष्ण परमहंसस्य पत्नी। आम्। न तु सेविका, पत्नी देवी। एषा शारदा। एषा शारदा। ओ सा भारतस्य द्वेषस्य विषयः अभवत्। सा विषया अभवत्। राष्ट्रस्य द्वेषस्य विषया अभवत्। एषा का? एषा काय नाव आहे यांचं? निर्मला। एषा निर्मला सीतारामन। वित्तमन्त्रिणी अस्ति सा। न स्मरन्ति? निर्मला सीतारामन। एषा निर्मला सीतारामन। निर्मला सीता, प्योर सीता। एषा का? एषा निर्मला सीता। आहा। एषा का? किरण। एषा किरण बेदी। एषा किरण बेदी। एषा का? एषा किरण बेदी। अस्तु, अहं न जानामि। एषा काय नाव? एषा मेरी कॉम। एषा मेरी कॉम। एषा मेरी कॉम। आहा। एषा का? एषा भारत माता। एषा भारत माता। वयं हिन्दवः देशं राष्ट्रं भारत माता इति संबोधयामः। वयम् एव एकं राष्ट्रमस्ति यत्र देशं माता इति संबोधयन्ति। कळतंय का? भारत असा एक देश आहे ज्या ठिकाणी देशाला आई म्हणतात. फक्त एकट्या भारतालाच आई म्हणतात, भारतामध्येच ना? हा, फक्त भारतामध्येच. हा, आपण त्याला जमिनीचा तुकडा समजत नाही. मी काय बोलतोय थोड्याच लोकांना कळेल.
आपण भारताला जमिनीचा तुकडा समजत नाही. ओके. वयम भारतम भूमेः भूभागाः न जानन्ति. देशम अस्माकं कृते माता अस्ति. अस्तु. अस्तु. कस्मिन् कस्मिन् धर्मे मातरम अपि माता इति न मन्यन्ते. कस्मिन् कस्मिन् धर्मे मातरम अपि माता न मन्यन्ते जनाः. किन्तु वयं भारतीयाः वयं हिन्दवः राष्ट्रं देशं माता इति मन्यामहे. माता इति मन्यन्ते. कळते काय बोलतोय? हो. आम. काही काही धर्मांमध्ये आईला सुद्धा आई म्हणत नाहीत. आपण मातीला आई म्हणतो, त्याला भारत म्हणतात. अस्तु. एषा भारत माता. सा यदि वस्तु व्यक्ति स्थानं दूरे अस्ति तर्हि सा, यदि समीपे अस्ति तर्हि एषा. आता काय लक्षात आलं? 4 गोष्टी. सह, एषः, सा, एषा. अस्तु. अन्तिमः अभ्यासम् अनन्तरं विरमामः. सः इदानीं बसयानं दूरे अस्ति वा समीपे अस्ति? दूरे अस्ति. हे बघा, मला माहिती तुम्हाला सगळे शब्द कळलेत, तरी पण मी प्रश्न मुद्दामून विचारतोय. ओके. ज्ञात्वा प्रश्नान् पृच्छामि. अहं जानामि, भवन्तः जानन्ति समीपम् इत्युक्ते किं, दूरे इत्युक्ते किं. तर्हि अपि ज्ञात्वा प्रश्नान् पृच्छामि. भवन्तः सर्वे उत्तरन्तु, उत्तरं यच्छन्तु. हा. तत् वाहनं. तत् किं? तत् वाहनम्. तत् वाहनं. पश्यतु. एषः कः? एषा का? तत् किं? पश्यतु. तत् वाहनं. तत् किं? पुष्पम. उत्तर कसं द्यायचंय? तत् पुष्पम. नाही. तत् किं? तत् पुष्पम. पूर्ण वाक्यातच उत्तर आलं पाहिजे. पूर्णेन वाक्येन उत्तरं यच्छन्तु. तत् किं? तत् पुष्पम्. तत् पुष्पम. तत् किं? तत् फलम्. फलम. तत् फलम्. तत् किं? तत् उपनेत्र. तत् उपनेत्रम्. उप इत्युक्ते समीपम्. यत् नेत्रस्य नेत्रयोः समीपम् अस्ति तत् उपनेत्रम्. कथमस्ति संस्कृत? शब्दे एव वस्तुनः अर्थः अस्ति. शब्दे एव निहितम् अस्ति. उप समीपे, नेत्रम डोळे, डोळ्यांच्या जवळ, त्याला उपनेत्र. तत् किं? परंतु उपनेत्रम्. तत् तत् उपनेत्रम्. तत् यदा दूरे अस्ति. समीपार्थे कथं वदिष्यामि? एषः एते उपन. पश्यतु. सः, एषः, सा, एषा. तत्, एतत्. एतत्. एतत् किं? सर्वे जानन्ति. एतत् व्यजनम्. एतत् व्यजनम. व्यजनम्. एतत् व्यजनं. पश्यतु. दिस्. एतत् किं? एतत् दूरचित्रवाहिनी. दूरचित्रवाणी. दूरदर्शम. दर्शनम्. एतत् दूरदर्शनम्.
एतत् किम् एतत् पर्णम् एतत् एतत् पर्णम् एतत् किम् एतत् पत्रम् एतत् पत्रं पर्णं समानमेव हा एतत् किम् अस्माभिः दृष्टं मराठी भाषायाम् अपि समानम् एव समानः एव समानः एव शब्दः अस्ति एतत् किम् एतत् द्वारम् वातायनं द्वारम् एतत् द्वारम् एतत् द्वारम् द्वारम् अस्ति वा वातायनं किं दृश्यते द्वारं द्वारमेव एतत् द्वारम् एतत् किम् एतत् एतत् गृहम् गृहम् एतत् गृहम् तत् एतत् षड् शब्दान् कः वक्तुम् इच्छति का वक्तुम् इच्छति कोण सांगेल 6 शब्द बोला सः एषः सा एषा तत् एतत् उत्तमम् प्रश्नम् अपि वदतु प्रश्नं कथं प्रष्टव्यम् प्रश्नः कथं प्रष्टव्यः सः एषः कः सा सम्यक् सा एषा का का सा क्रमः कथमपि भवेत् चिन्ता नास्ति तत् किम् तत् एतत् एतत् तत् किम् एतत् अस्तु एकवारं पुनः पश्यन्तु सः कः एषः सा का एषा तत् किम् एतत् सम्यक् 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 कुत्र गतवान् अस्तु कक्षा समाप्ता किन्तु किञ्चित् इतोपि पश्यामः पश्यतु यदि कापि शङ्का अस्ति काहि शङ्का चेत् पृच्छन्तु पश्यतु सः अत्र एकवचन द्विवचन बहुवचनं सर्वं दिसते का तुम्हाला स्क्रीनवर हो पटे द्रष्टुं शक्नुवन्ति शक्नुमः पटे द्रष्टुं शक्नुमः बघा सः शुकः अच्छा हे आपण नाही बघितले ना अजून एक वचनच फक्त पाहिले अस्तु एतत् अग्रे सः एषः सा एषा तत् एतत् सम्यक् पश्यतु सः कः सः शिक्षकः सः शिक्षकः ओके एतत् सर्वम् अनन्तरं पश्यामः एतत् सर्वम् अस्माभिः पठनीयम् अस्तु इदानीम् अत्र एव विरमामि पश्यामि किमपि पाठयितुम् इच्छति आं वा न अपि अस्माभिः दृष्टम् न श्वः मेलिष्यामः अनन्तरं पश्यामः क्षम्यताम् अद्य किमपि आवश्यकं कार्यमस्ति श्वः मेलिष्यामः पुनः मिलामः ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति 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 हरिः ओम् धन्यवाद सर शुभरात्री धन्यवाद गुरुजी शुभरात्री सर शुभरात्रिः